वक्रतुंड महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरुवे नमः। पृथिव्यां त्रीणि रत्नानि जलमन्नं भासितं मूढे पाषाणखण्डेषु रत्नसंज्ञा विधीयते। सत्येन धार्यते पृथ्वी सत्येन तपते रविः सत्येन वाति वायुश्च सर्वं सत्ये प्रतिष्ठितम्। यथा देशस्तथा भाषा यथा राजा तथा प्रजा यथा भूमिस्तथा तोयं यथा बीजं तथाङ्कुरः। पक्षिणां बलमाकाशं बलानां रोदनं बलं दुर्बलस्य बलं राजा मत्स्यानामुदकं बलम्। शैले शैले न माणिक्यं मौक्तिकं न गजे गजे साधवो न हि सर्वत्र चन्दनं न वने वने। अहिंसा परमो धर्मः तथा हिंसा परो दमः अहिंसा परमं दानम् अहिंसा परमं तपः। आरोग्यं परमो लाभः सन्तोषः परमं धनं विश्वासः परमं मित्रं राष्ट्रसेवा परं सुखम्। जननी जन्मभूमिश्च जाह्नवी च जनार्दनः जनकः पञ्चमश्चैव जकारः पञ्चदुर्लभः। स्थानभ्रष्टा न शोभन्ते दन्तः केशा नखा नरः इति विज्ञाय मतिमान् स्वस्थानं न परित्यजेत्। सुलभाः पुरुषा राजन् सततं प्रियवादिनः अप्रियस्य च पथ्यस्य वक्ता श्रोता च दुर्लभः। पुण्यस्य फलम् इच्छन्ति पुण्यं नेच्छन्ति मानवाः फलं पापस्य नेच्छन्ति पापं कुर्वन्ति नित्यशः। अष्टादशपुराणेषु व्यासस्य वचनं द्वयं परोपकारः पुण्याय पापाय परपीडनम्। गते शोको न कर्तव्यो भविष्यं नैव चिन्तयेत् वर्तमानेन कालेन वर्तयन्ति विचक्षणाः। वृथा वृष्टिः समुद्रेषु वृथा तृप्तस्य भोजनं वृथा दानं समर्थस्य वृथा दीपो दिवापि च। नरस्याभरणं रूपं
रूपस्याभरणं गुणः गुणस्याभरणं ज्ञानं ज्ञानस्याभरणं क्षमा चन्दनं शीतलं लोके चन्दनादपि चन्द्रमः चन्द्रचन्दनयोर्मध्ये शीतला साधुसङ्गतिः गङ्गा पापं शशीतापं दैन्यं कल्पतरुस्तथा पापं तापं च दैन्यं च घ्नन्ति सन्तो महायशः